कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। कोणस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः।
ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ ಕೂಳಸ್ಥಾಪಿಂಗಲೋ ಅಭ್ರುಃ ಕೃಷ್ಣೋ ರೌದ್ರಾಂತಕೋ ಯಮಃ ಸೌರಿಃ ಶನೈಶ್ಚರೋ ಮಂದಃ ಪಿಪ್ಪಲಾದೇನ ಸಂಸ್ತುತಃ
कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थापिङ्गलो अभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः
कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोढस्थापिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः
कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्था पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः
कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कोणस्थः पिङ्गलो अभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः
कूढस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्त्रको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः कूढस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः।